तन्तुवायजीवनम्। एषः तन्तुवायः काञ्चीपुरे वसति। एषः तन्तुवायः काञ्चीपुरे वसति। प्रातःकाले सः पेटिकां गृह्णाति। पेटिका द बाक्स्। प्रातःकाले सः पेटिकां गृह्णाति। सः वाणिज्यवीथिं प्रति गच्छति। वाणिज्यवीथि मार्केट् प्लेस्। सः वाणिज्यवीथिं प्रति गच्छति। तत्र सूत्रविक्रेता उपविशति। सूत्रविक्रेता द थ्रेड् सेल्लर्। तत्र सूत्रविक्रेता उपविशति। तत्र नानावर्णानि पट्टसूत्राणि सन्ति। पट्टसूत्राणि सिल्क् थ्रेड्स्। तत्र नानावर्णानि पट्टसूत्राणि सन्ति। सुवर्णसूत्राणि अपि तत्र दृश्यन्ते। सुवर्णसूत्राणि गोल्डन् थ्रेड्स्। सुवर्णसूत्राणि अपि तत्र दृश्यन्ते। सः सूक्ष्मसूत्राणि सावधानं परीक्षते। सूक्ष्मसूत्राणि थिन्नेस्ट् थ्रेड्स्। सः सूक्ष्मसूत्राणि सावधानं परीक्षते। सः आवश्यकानि सूत्राणि चयनं करोति। चयनं करोति he chooses। सः आवश्यकानि सूत्राणि चयनं करोति। अपराह्ने तन्तुवायः कार्यम् आरभते। अपराह्ने इन् द आफ्टर्नून्। अपराह्ने तन्तुवायः कार्यम् आरभते। सः तन्तुवाययन्त्रस्य समीपे उपविशति। समीपे नियर्बै। सः तन्तुवाययन्त्रस्य समीपे उपविशति। पादयोः सहायेन यन्त्रं चालयति। पादयोः यूसिङ्ग् द फीट्। पादयोः सहायेन यन्त्रं चालयति। हस्ताभ्यां सूत्राणि नियन्त्रयति। नियन्त्रयति he controls। हस्ताभ्यां सूत्राणि नियन्त्रयति। दीर्घकालं सः एकमेव वस्त्रं वयति। वयति weaves। दीर्घकालं सः एकमेव वस्त्रं वयति। सायंकाले सः निर्मितं वस्त्रं परीक्षते। एक्सामिन्स्। परीक्षते। सायंकाले सः निर्मितं वस्त्रं परीक्षते। अग्रिमदिने विक्रयाय सज्जं करोति। अग्रिमदिने द नेक्स्ट् डे। अग्रिमदिने विक्रयाय सज्जं करोति। तस्य हस्तकला भारतीयपरम्परायाः गौरवमस्ति। हस्तकला हैण्डिक्राफ्ट्। तस्य हस्तकला भारतीयपरम्परायाः गौरवम् अस्ति। काञ्चीपुरवस्त्राणि देशे प्रसिद्धानि सन्ति। प्रसिद्धानि वेरि फेमस्। काञ्चीपुरवस्त्राणि देशे प्रसिद्धानि सन्ति।